समवेदायुत्सवः मामता पाण्डवाश्चैव किमकुर्वत सञ्जय। सञ्जय उवाच दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तः भीमार्जुनसमायुधि युयुधानो विराडश्च द्रुपदश्च महारथः दृष्टकेतुश्चेकितानः काशीराजश्च वीर्यवान् पुरुजित् कुन्दिभोजैश्च शैव्यश्च नरपुङ्गवः युधामन्युश्च विक्रान्त उत्तमौजाश्च ब्रवीमि ते भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विदग्धश्च सौभदत्तश्च गैवतः अन्ये च बेगवः शूराः मदर्थे त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः अपर्याप्तं तदस्माकं दलं भीष्माभिरक्षितं पर्याप्तं विदमेतेषां दलं भीमाभिरक्षितम् अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्ममेवाभिरक्षन्तो भवन्तः सर्व एव हि तस्य सञ्जनयन् हर्षं गुरुवृद्धपितामहः सिंहना कायक्लेशभयात् त्यजे स कृत्वा राजसं त्यागं नैव त्यागफलं लभे। कार्यमित्येव यत्कर्म नियतं क्रियते अर्जुन संगं त्यक्त्वा फलं चैव स त्यागः सात्विको मदः। न द्वेष्टि अकुशलं कर्म कुशलेनानुषज्यते त्यागी सत्त्वसमाविष्टो मेधावी छिन्न संशयः। न हि देहभृता शक्यं त्यक्तुं वाक्येन बुद्धिमोहयसि मे तदेकं वद निश्चित्य येन श्रेयोऽहमाप्नुयाम्। श्री भगवानुवाच योगेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनाम्। न कर्मणामनारम्भात् नैष्कर्म्यं पुरुषोऽश्नुते न च सन्न्यसनादेव सिद्धिं समधिगच्छति। न हि कश्चिक्षणमपि जातुतिष्ठत्य कर्मकृत् कार्यदेह वशः कर्म सर्वप्रकृतिजैर्गुणैः। इंद्रियाणि संयम्य यास्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचारमुच्यते। यस्त्विन्द्रियाणि मनसा नियम्यारभते अर्जुन कर्मेन्द्रियैः कर्मयोगम् असक्तः स विशिष्यते। नियतं कुरु कर्म त्वं कर्मज्ञायोग्य कर्मणः शरीरयात्रा विजते न प्रसिद्ध्येत कर्मणः। यस्मार्थात् कर्मणोऽन्यत्र लोकोऽयं कर्मबन्धनः तदर्थं कर्म कौन्तेय मुक्तसङ्गः समाचर। सह यज्ञा प्रजा सृष्ट्वा गुरोवाच प्रजापतिः अनेन प्रसविष्यत्वं यशवोत्कृष्टकामकृत्। देवान् भावयतानेन ते देवा भावयन्तु वः परस्परं भावयन्तः श्रेयः परमवाप्स्यथ। इष्टान् भोगान् धियो देवाः हास्यन्ते यज्ञभाविदाः तैर्दत्तानं प्रदायैभ्यः यो भुङ्क्ते तेनैव सः। शिष्टाशिनः सन्तो मुच्यन्ते सर्वकिल्बिषैः भुञ्जते ते सुखं पापाः ये पचन्त्यात्मकारणात्। अन्नात् भवन्ति भूतानि पर्जन्यादन्नसम्भवः यज्ञात् भवति पर्जन्यः यज्ञकर्मसमुद्भवः। कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षरसमुद्भवम्। प्रददास्तस्य शाखाः पुनः प्रवृद्धा विषयप्रवालाः अधश्च मूल्यान्यनुसन्ददानि कर्मानुगन्धीनि मनुष्यलोके। ननुभवस्येन तथोपलभ्यते नान्दो न चादर्न च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन चित्वा
ततः पदं तत्परिमार्गितव्यं यस्मिन् यदा न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यदा प्रवृत्तिर्वृता पुराणी धर्मानमोहादिसङ्गदोषाः अध्यात्मनित्या विनिवृत्तकामाः दुर्गैर्विमुक्ता सुखदुःखसज्ञैः गच्छन्त्यमूढा पदमव्ययं न तद्भासयते सूर्यो न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तत्धाम परमं मम ममैवांशो जीवलोके जीवभूतसनातनः मनःषष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यदवाप्नोति यच्चाप्युत्क्रामतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि वाशया श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते उत्क्रामन्तं स्थितं वापि पुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति कामा सरक्तिहरा तद्वत्